श्यामला नवरत्नमालिकास्तवं ध्यानश्लोकौ कदाचित् विपञ्चिकां कुटिलकुन्तलालङ्कृतां कुशेशनिवेशिनां कुटिलचित्तविद्वेषिणीं मदालसगतिप्रियां मनसि जारि राज्यश्रियं मतङ्गकुलकन्यकां मधुरभाषिणीमाश्रये कुन्दमुकुलाग्रदन्तां कुङ्कुमपङ्केन लिप्तकुचभाराम् आनीलनीलदेहा मम्बामिखिलाण्डनायिकां वन्दे अतस्तोत्रम् ओङ्कारपञ्चऋषिकीमुपनिषद्दु दानकेलिकलकण्ठीम् आगमविपिनमयूरी मार्यामन्तर्विभावे गौरीं दयमानदीर्घनयनां देशिकरूपेण दर्शिताभ्युदयां वामुकुचनिहितवीणां वरदां सङ्गीतमातृकां वन्दे श्यामलिमौसुकुमार्यां सौन्दर्यानन्दसम्पदुन्मेषां तरुणीं मकुरनूपुरां मदजलकल्लोललोचनां वन्दे नखमुखमुखरितवीणा नादरसास्वादनवनवोल्लसं मुखमम्बमोदयतु मा मुक्ताताटङ्कमरुद्धहसितं ते सरिगमपदनिरतितां तां वीणसङ्क्रान्तकान्तहस्तान्तां शान्तां मृदुलस्वन्तां कुचभरतान्तां नमामि शिवकान्ताम् औटुतटघटित चूलिताडित तालीपलाशताण्टकां वीणावादनलेशकम्पितशीर्षां नमामि मातङ्गीं वीणारवाणुपङ्कं विकलकचामोदमाधुरिभृङ्गं करुणापूरतरङ्गं कलये मातङ्गकन्यकापाङ्गं मेचकमासेचनकं मिथ्यादृष्टान्तमध्यभागं ते मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं वन्दे मणिभङ्गमेचकाञ्ची मातङ्गी नौमि सिद्धमातङ्गीं यौवनवनसारङ्गी सङ्गीताभ्योरुहानुभवभृङ्गीं नवरत्नमाल्यमेतत्रचितं मातङ्गकन्याकवर्णं य पठति भक्त्युक्तसफलस्य भवति शिवाकृपपात्रम् प्रपञ्चपञ्चीकृतकनिदानपदपांसवे वीणावेणुषुकालप प्रवीणमहसे नमः इति श्यामलनवरत्नमालिकास्तव सम्पूर्णः।